यावत्रं धीभक्त्यादिगुणार्णवम् प्रवणं वन्दे रम्यजामातरं मुनिं यो युग्मरुक्मं व्यामोहतस्तेतराणि तृणाय मेने अस्मद्गुरोर्भगवतोऽस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये। अशेषचिदचिद्वस्तु शेषिणे शेषशायिने निर्मलानन्दकल्याणनिधये विष्णवे नमः। परं ब्रह्मैवाज्ञं भ्रमपरिगतं संसरि तत्परोपाध्यालीढं विभुषुभस्यास्पदमिति श्रुतिन्यायापेतं जगति विततं मोहनमिदं तमो येनापास्तं स विजयते यामुनमुनिः ಇದೊಂದು ಭಾಗಕ್ಕೆ ಪಾರಾಯಣ ಪಣ್ಣೋದು ಕೂಡ ಕೊಂಡೋಣ इति योऽसौ आदित्यमण्डलान्तर्वर्ती तप्तकार्तस्वरगिरिवरप्रभः सहस्रांशुशतसहस्रकिरणः गम्भीराम्भस्सं समुद्भूत पुण्डरीकदलामलयायते यक्षणः शुभ्रूललाटः सुनासः सुस्मिताधरविद्रुमः सूरचिरकोमलगण्डः कम्बुग्रीवः समुन्नतां सविलम्बिचारुरूपदिव्यकर्णकिसलयः पीनवृत्तायतभुजः चारुतर आताम्रकरतलानुरक्त रक्ताङ्गुलीभिः अलङ्कृतः तनुमध्यः विशालवक्षस्थलः समविभक्तसर्वागः अनिर्देश्य दिव्यरूपसंहनन स्निग्धवर्णः प्रबुद्धपुण्डरीकचारुचरणयुगलः स्वानुरूपपीताम्बरधरः अमलकिरीटकुण्डलहारकौस्तुभकेयूरकटकनूपुर उदर बन्धनाद्यपरिमिताश्चर्यानन्तदिव्यभूषणः शङ्खचक्रगदासिशार्ङ्गश्रीवत्स वनमालालङ्कृतः अनवधिकातिशयसौन्दर्याहृतशेषमनोवृत्तिः लावण्यामृतपूरित अशेषचराचरभूतजातः अत्यद्भुत अचिन्त्यनित्ययौवनः पुष्पः स सुकुमारः पुष्पगन्धः पुष्पगन्धवासित अनन्तदिगन्तरालः त्रैलोक्याक्रमणवृत्त गम्भीरभावः करुणानुरागमधुरलोचनावलोकिताश्रितवर्गः पुरुषवरो दृश्यते सः निखिलजगदुदयविभवलयलीलः निरस्तसमस्तहेयः समस्तकल्याणगुणनिधिः श्वेतरसमस्तवस्तुविलक्षणः परमात्मा परं ब्रह्म नारायणः इत्यवगम्येते तद्धर्मोपदेशात् स एव सर्वेषां लोकानाम् ईशः सर्वेषां कामानां स एष सर्वेभ्यः पाप्मभ्यः उदितः इत्यादिदर्शनात् तस्यैते गुणाः सर्वस्य वशी सर्वस्येषानः अपहतपाप्मा विजरो विमृत्यो विशोको विजिघत्सः अपिपासः सत्यकामः सत्यसङ्कल्पः इत्यादि इत्यनन्तं विश्वतः परमन्नित्यं विश्वन्नारायणं हरिं पतिं विश्वस्यात्मेश्वरम् इत्यादि वाक्यप्रतिपादिताः वाक्यकारश्च अस्मद्गुरुपरम्परायै नमो नमः। श्रीमद्वेदार्थसङ्ग्रहे परमपुरुषस्य दिव्यरूपादिविषये वाक्यकाराणां द्रविडभाष्यकाराणां च प्रमाणम्। वाक्यकारश्च एतत्सर्वमाह हिरण्मयः पुरुषो दृश्यते इति प्राज्ञः सर्वान्तरस्याल्लोककामेशोपदेशात् तथोदयमात्मा तथोदयात् पाप्मना इत्यादिना तस्य च रूपस्य नित्यतादिवाक्यकारेणैव प्रतिषिद्धम् स्याद्रूपं कृतकमनुग्रहार्थं तच्चेतसां
ऐश्वर्यादिति उपासितुः अनुग्रहार्थः परमपुरुषस्य रूपसङ्ग्रहः इति पूर्वपक्षं कृत्वा रूपं वा अतीन्द्रियमन्तःकरणप्रत्यक्षं तन्निर्देशादिति यथा ज्ञानादयः परस्य ब्रह्मणः स्वरूपतया निर्देशात् स्वरूपभूतगुणाः तथेदमपि रूपं श्रुत्या स्वरूपतया निर्देशात् स्वरूपभूतमित्यर्थः। भाष्यकारेण एतद्व्याख्यातम् अंजसैव विश्वसृजो रूपं तत्तु न चक्षुषा ग्राह्यं मनसा त्वकलुषेण साधनान्तरवता गृह्यते न चक्षुषा गृह्यते नापि वाचा मनसा तु विशुद्धेन इति श्रुतेः। न ह्यरूपायाः देवतायाः रूपमुपदिश्यते यथा भूतवादिः शास्त्रं महारजनं वासः वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तादिति प्रकरणान्तरनिर्देशाच्च साक्षिणः इत्यादिना हिरण्मय इति रूपसामान्याच्चन्द्रमुखवत् न मयडत्र विकारमादाय प्रयुज्यते अनारभ्यत्वादात्मनः इत्यन्तेन यथा ज्ञानादिकल्याणगुणानन्त्यनिर्देशात् अपरिमितकल्याणगुणविशिष्टः परं ब्रह्म इत्यवगम्यते विशिष्टं परं ब्रह्मेत्यवगम्यते। एवम् आदित्यवर्णं पुरुषः इत्यादि निर्देशात् स्वाभिमतस्वानुरूपकल्याणतमरूपः परब्रह्मभूतः पुरुषोत्तमो नारायणः इति ज्ञायते। तथा अस्येषाना ह्रीश्च ते लक्ष्मीश्च पत्न्यौ सदा पश्यन्ति सूरयः तमसः परस्तात् क्षयं तमस्य रजसः पराके इत्यादिना पत्नी परिजनस्थानादीनां निर्देशादेव तथैव सन्तीत्यवगम्यते। यथाह भाष्यकारः यथाभूतवादिः शास्त्रमिति एतदुक्तं भवति। यथा सत्यं ज्ञानमनन्तं ब्रह्म इति निर्देशात् परमात्मस्वरूपं समस्तहेयप्रत्यनीकानवधिकानन्दैकतानतया अपरिच्छेद्यतया च सकलेतरविलक्षणं यथा यः सर्वज्ञः सर्ववित् परास्य शक्तिर्विविधैव श्रूयते स्वाभाविकी ज्ञानबलक्रिया च तमेव भान्तमनुभाति सर्वं तस्य भासा सर्वमिदं विभाति इत्यादि निर्देशात् निरतिशयासङ्ख्येयाश्च गुणाः सकलेतरविलक्षणाः यथा आदित्यवर्णम् इत्यादि निर्देशात् रूपपरिजनस्थानादयश्च सकलेतरविलक्षणाः स्वासाधारणाः अनिर्देश्य स्वरूपस्वभावाः इति। वाक्यकारश्च एतत् सर्वमाह। एतद्विषये वाक्यकारस्यापि सम्मतिं दर्शयति। नाम परमपुरुषस्य दिव्यरूपादिविषये दिव्यरूपादिकं साकारवत्वं दिव्यमङ्गलविग्रहवत्वं देशविशेषस्थानवत्वं देशविशेषवत्वम् एतत् सर्वञ्च श्रुत्यनुगुणम् उपपाद्य इदानीं तमेव अर्थतत्त्वं परम्परायामपि आगताः सर्वेपि पूर्वाचार्याः अनुब्रूयुः। तेषाम् अनुसृत्यैव वचनं वर्तते इति दर्शयति। तत्र यद्वाक्यं तत्र श्रुतौ अस्ति हिरण्मयः पुरुषः
ಹಿರಣ್ಯಶ್ಮಶ್ರುಃ ಹಿರಣ್ಯಕೇಶಾಃ ಆಪ್ರಣಖಾತ್ ಸರ್ವ ಏವ ಸುವರ್ಣಃ ಇತಿ ತದನುಸೃತ್ಯೈವ ತೇಷಾಮಪಿ ವಾಕ್ಯಂ ಹಿರಣ್ಮಯಃ ಪುರುಷೋ ದೃಶ್ಯತೆ ಸ ಚ ಪ್ರಾಜ್ಞಃ ಸರ್ವಾಂತರಃ ಅಂತರ್ಯಾಮಿ ಸ್ವರೂಪೇ ಯದುಪಪಾದಿತಂ ತಮಪಿ ಉಪಾದಾಯ ದರ್ಶಯತಿ ಸ್ಯಾಲ್ಲೋಕಕಾಮೇಶೋಪದೇಶಾತ್ ತಥೋದಯಾತ್ ಪಾಪ್ಮನಾ ಪಾಪ್ಮನಾ ಉದಿತಃ ಅತಃ ತಮ್ ಉದಿತಿ ನಾಮ ಇತ್ಯೇವಂ ರೂಪೇಣ ಯತ್ ಶ್ರುತಿವಾಕ್ಯಂ ವರ್ತತೆ स एष सर्वेभ्यः ಪಾಪೇಭ್ಯಃ ಪಾಪ್ಮಭ್ಯಃ ಉದಿತಃ ತದೇವ ತಥೋದಯಾತ್ ಪಾಪ್ಮನಾ ಪಾಪ್ಮನಾ ಉದಯಾತ್ ಅಯಂ ಉತ್ ನಾಮ ಪಾಪಸಂಬಂಧ ಏವ ನಾಸ್ತಿ ತತ್ಕೃತೆ ತಸ್ಮಾತ್ ಅತಿರಿಕ್ತಃ ಇತ್ಯರ್ಥಃ एवं लोककामेशोपदेशात् लोके यद्यत् कामादिकं वर्तते इच्छादिकं वर्तते ऐश्वर्यादिकं वर्तते तस्य सर्वस्यापि अयम् ईशः अतः लोककामेशः इत्येवं रूपेणापि उपपादितः अतः तदुत उपदेशात् अयं स प्राज्ञः अयं सर्वान्तरः अयं हिरण्मयः पुरुषः इत्येव श्रुतिषु दृश्यमान अर्थविशेषः अस्मत्कृते साक्षात्कृतः भवति तस्य च रूपस्य अनित्यतादि वाक्यकारेण एव प्रतिषिद्धम् तस्य परमपुरुषस्य रूपस्य रूपम् इत्याकारकम् आगत्य गतं सगुणावस्थायामेव तद्रूपादिकं पूर्वावस्थायामेव रूपादिकम् अनन्तरं तु नास्ति सः तु तत्र तु निर्गुणः निराकारः अत्र तु सगुणः सालोकः सर्वमङ्गलविग्रहः इति कदाचित् उपपादनमपि स्यात् खलु तदानीं तद्रूपम् अनित्यं नास्ति तदीयः लोकः अनित्यो नास्ति तदीयं कामेशत्वादिकं निखिलमपि अनित्यं न सर्वं नित्यमेव अतः तदीय नित्यतादि प्रतिषिद्धम् तस्य प्रतिषेधः अपि कृतः तस्य रूपस्य परमपुरुषस्य रूपस्य गुणस्य ऐश्वर्यस्य अनित्यतादि वाक्यकारेणैव प्रतिषिद्धं निषिद्धं स्याद्रूपं कृतकमनुग्रहार्थं तच्चेतसाम् आश्चर्यात् तच्चेतसाम् ऐश्वर्यात् इति उपासितुः अनुग्रहार्थः परमपुरुषस्य रूपसंग्रहः इति पूर्वपक्षं कृत्वा तच्चेतसाम् ऐश्वर्यात् एतत् सर्वं परमपुरुषस्य एतद्रूपम् एतादृशवैभवादिकं निखिलमपि केवलम् अनुग्रहार्थं केषाम् अनुग्रहार्थं ये परम् उपासितारः वर्तन्ते तेषाम् अनुग्रहार्थं वस्तुतः तु सः निराकारः निरूपः किमपि रूपं नास्ति केवल चेतनस्वरूपः इत्येवं रूपेण उपपाद्यमान अर्थतत्त्वमस्ति खलु तमेव उपादाय पूर्वपक्षं कृत्वा उपासितुः अनुग्रहार्थः परमपुरुषस्य रूपसंग्रहः वात्सल्य ऐश्वर्य सौन्दर्य लावण्य इत्यादि रूपेण उपपाद्यमान रूपादिकमपि निखिलं केवलं तदीय उपासकानाम् अनुग्रहार्थम् इति पूर्वपक्षं कृत्वा रूपं वाह अतीन्द्रियमन्तःकरणम् अन्तःकरणप्रत्यक्षं तन्निर्देशादिति यथा ज्ञानादयः परस्य ब्रह्मणः स्वरूपतया निर्देशात् स्वरूपभूतगुणाः
तथा इदमपि रूपं श्रुत्या स्वरूपतया निर्देशात् स्वरूपभूतमित्यर्थः। रूपं वा अतीन्द्रियमन्तःकरणप्रत्यक्षं तन्निर्देशात्। रूपम् एतत् सर्वमपि यद्वर्तते तत् अतीन्द्रियं परमपुरुषस्य अतीन्द्रियत्वम् इन्द्रियातीतरूपेण स्थितिः एतत् सर्वमपि परमपुरुषस्य यद् ಅಂತಃಕರಣಪ್ರತ್ಯಕ್ಷಂ ತದಂತಹ ವಿದ್ಯಮಾನಗುಣವಿಶೇಷರೂಪೇಣ ವಿದ್ಯಮಾನ ಸಾಕ್ಷಾತ್ಕ್ರಿಯಮಾಣಂ ಸ್ವರೂಪಂ ಕಥಂ ತನ್ನಿರ್ದೇಶಾತ್ ಏವಮೇವ ಶ್ರುತಿಷು ಉಪಪಾದನಾತ್ ಏವಮೇವ ನಿರ್ದೇಶಃ ಕೃತಃ ಅತಃ ತದ್ರೂಪಾದಿಕಂ ನಿಖಿಲಮಪಿ ಪರಮಪುರುಷಸ್ಯ ಯದ್ವರ್ತತೆ ತತ್ ನಿತ್ಯರೂಪೇಣ ವಿದ್ಯಮಾನಂ ಕೇವಲಂ ಉಪಾಸಕಸ್ಯ ಅನುಗ್ರಹಾರ್ಥಂ ಸಾಮಯಿಕರೂಪೇಣ ವಿದ್ಯಮಾನಂ ನಾಸ್ತಿ ಸಾರ್ವಕಾಲಿಕಂ ತದೀಯಂ ರೂಪಂ ತತ್ಕಥಮುಚ್ಯತೆ ಯಥಾ ಪರಮಪುರುಷಸ್ಯ ಸ್ವರೂಪರೂಪಗುಣಾಃ ತಥೈವ ಇಮೇಪಿ ಗುಣಾಃ ಸ್ವರೂಪರೂಪಾಃ ಏವ ಸರ್ವೇಪಿ यथा सत्यं ज्ञानमनन्तं ब्रह्म इत्यत्र सत्यस्वरूपः अनन्तस्वरूपः ज्ञानस्वरूपः इत्येवं रूपेण उच्यते तत्तु परमपुरुषस्य स्वरूपमेव तत्तु सर्वथा उपासकस्य उपासनावस्थायामपि भवति उपासकः उपासनं कृत्वा परमपुरुषं यदा अवाप्नोति तदनन्तरमपि तदीयं स्वरूपं तथैव भवति यथा ज्ञानादिकं तदीयं स्वरूपं तथैव अन्यदपि रूपादिकं यद्यत् प्रतिपादितं वात्सल्य सौशील्य औदार्यादिरूपेण तदीयं रूपादिकम् आकारादिकं विश्वरूपवत्वम् इत्यादिकं च वैभवपूर्णं स्वरूपादिकं यत् उपपादितं तदपि सर्वं तदीयस्वरूपमेव स्वरूपं तु नापगच्छति यदि स्वरूपम् अपगतं तर्हि स एव अपगतः अतः यथा ज्ञानं स्वरूपं तथैव अन्यदपि निखिलं गुणादिकं श्रुतौ उपपादितं वैभवपूर्णं निखिलमपि तदीयं स्वरूपमेव अतः तस्य अनित्यत्वं सर्वथा निषिध्यते इत्यभिप्रायः दर्शयन्ति पश्यन्तु इदं रूपं श्रुत्या स्वरूपतया निर्देशात् स्वरूपभूतमित्यर्थः कथं ज्ञानादयः परस्य ब्रह्मणः स्वरूपतया निर्देशात् यथा स्वरूपभूताः गुणाः तथा अन्येपि रूपादयः सर्वेपि आकारादयः सर्वेपि दिव्य ऐश्वर्यादिकं च सर्वमपि परमपुरुषस्य स्वरूपभूतमेव अतः तेषाम् अनित्यत्वं न भवति अनित्यत्वं सर्वथा निषिद्धं भवति दूरीकृतं भवति सर्वथा नाङ्गीकारार्हम् इत्यर्थः एतद्वाक्यमेव नाम रूपं वा अतीन्द्रियमन्तःकरणप्रत्यक्षं तन्निर्देशात् इति यत् वाक्यकारवचनं वर्तते तदेव व्याख्यानं कुर्वन् भाष्यकारः अपि अवदत् किमिति अञ्जसैव विश्वसृजो रूपं तत्तु न चक्षुषा ग्राह्यं मनसा त्वकलुषेण साधनान्तरवता गृह्यते तदेवोक्तं न चक्षुषा गृह्यते नापि वाचा परमपुरुषस्य रूपं चक्षुषा गृहीतुं न शक्यं वचसापि उपपादयितुं न शक्यं कुतः तद्रूपं नास्ति इति कदाचित् पूर्वपक्षिणः ब्रूयुः अतः तद्वाक्यं कीदृशम् इति अस्माभिः आलोकनीयम्
अस्माभिः यत् चक्षुषा तदीयं रूपम् इदानीम् एतस्मिन् लोके गृह्यते तावदेव न इत्यभिप्रायः। यच्च अस्माभिः मनसा चिन्त्यते तावदपि न ततोपि अधिकम् इत्यर्थः। नाम ततोप्यतिरिक्तं ततोप्यतिशायितं। तद्दृष्ट्या एव परमपुरुषस्य स्वरूपं वाचाम् अगोचरं। तदेव तत्र भणितं न चक्षुषा नापि वाचा अपि तु कथं मनसा तु विशुद्धेन विशुद्धमनोग्राह्यं तदीयं स्वरूपं। विशुद्धं मनः यस्य यदा भवति तदानीं तदीयं स्वरूपं गृहीतुं शक्नोति सः उपासकः साक्षात्कर्ता। अतः तद्रूपमेव नास्ति इति वक्तुं न शक्यते। तद्रूपं तदीयं सार्वकालिकम्। एषः उपासकः स्वकीययोग्यतानुगुणं तद्रूपस्य साक्षात्कारं कर्तुमर्हति। न चक्षुषा गृह्यते नापि वाचा अपि तु विशुद्धेन मनसा। तदेव मनसा तु अकलुषेण कालुष्यरहितेन मनसा अन्यत् किमपि साधनान्तरादिकं वर्तते चेदपि अकलुषितं मनः नास्ति तर्हि तद्गृहीतुं न शक्यम्। अकलुषं मनः अस्ति चेत् साधनान्तरवता अपि तत् स्वरूपं ग्रहणयोग्यं भवति। तदेव तत्र न चक्षुषा गृह्यते नापि वाचा मनसा तु विशुद्धेन इत्युक्तम्। एतत् श्रुतिवाक्यस्य आलोचनेन अस्मत्कृते एतत् स्फुटं भवति। तन्निर्देशात् इत्युक्तं खलु। निर्देशः कुत्र? अत्र मनसा तु विशुद्धेन इत्येवं रूपेण निर्देशस्य विद्यमानत्वात् अन्तःकरणादिकं यद्वर्तते अंजसैव विश्वसृजो रूपम् अंजसैव विश्वसृजो रूपं तत्तु न चक्षुषा ग्राह्यं। परमपुरुषस्य रूपम् अंजसा नाम क्षणिकं, क्षणकाले गृहीतुं शक्यम्, अनन्तरं तु न भवति। अंजसैव एकदैव भवति। तत्तु कदापि कथम् इति चेत् विद्युतो विद्युतता इतीन्द्यमीमिषता इत्यधिदैवतम् इत्याद्युक्तरीत्या विश्व न चक्षुषा ग्राह्यं तत् अंजसैव भवति, तदपि तडिदिव भवति। अतः तस्य अभिप्रायः कः इति चेत् विशुद्धं मनः यदा भवति तदानीं तद्ग्रहणयोग्यं भवति इत्यभिप्रायः। तदेव वयं व्यवहारमपि कुर्मः खलु। यदा सत्त्वगुणमभिवर्धितं तदानीमेव अस्मत्कृते एतादृशभावनातिशायितस्वरूपादीनां परमपुरुषस्य ग्रहणयोग्यता भवति इत्येवं रूपेण। न ह्यरूपायाः देवतायाः रूपमुपदिश्यते। देवतायाः परमपुरुषस्य परदैवस्य रूपमेव नास्ति, अरूपस्य तस्य रूपम् अत्र उपदिश्यते। निर्गुणस्य निराकारस्य तस्य आकारादिकं विश्वस्वरूपवत्वं वात्सल्यादिगुणगणमण्डितत्वम् इत्यादिकम् अत्र उपदिश्यते इति तु न। अरूपायाः देवतायाः रूपम् अत्र न उपदिश्यते। कुतः? यथाभूतवादिः शास्त्रं यद्वर्तते तदैव उपदिश्यति। यथाभूतं तथैव उपदिश्यति, यथा वर्तते तथैव उपदिशति शास्त्रम्। अन्यथा शास्त्रमेव अयथार्थवादी इत्येवं रूपेण स्यात्। अयथार्थं तु न प्रतिपादयति, यथा वर्तते तथैव। नाम देवतायाः रूपमस्ति तदेव उपदिशति, रूपं नास्ति तथापि शास्त्रम् उपदिशति। केवलम् उपासक अनुग्रहार्थम्
इत्यादिरूपेण व्याख्यानादिकं यत् वर्तते तत् केवलं तत्समये उपपादनवेलायां योग्यमिव भाति, तत्तु न वस्तुतत्वम् इत्यभिप्रायः। अतः वदति न हि अरूपायाः यथाभूतवादिः शास्त्रं महारजनं वासः वेदाहमेदं पुरुषं महान्तं। परमपुरुषस्य कृते एतत् अम्बरतलमेव पूर्णरूपेण वासोरूपेण वर्तते, वस्त्ररूपेण वर्तते। तस्य रूपं कीदृशम् इति चेत् आदित्यवर्णं, तमसः परस्तात् विद्यमानं, नाम तमस्सम्बन्धः एव नास्ति, अंधकारात् पूर्णरूपेण अतिरिच्य विद्यमानमिदं स्वरूपम्। आदित्यवर्णम् अन्यत्र तत्रैव पुरुषसूक्ते तमसः परस्ताद् विद्यमानम् इत्यादि प्रकरणान्तरनिर्देशात् साक्षिणः इत्यादिना हिरण्मयः इति रूपं रूपसामान्यात् चंद्रमुखवत् तस्य यथा चंद्रस्य मुखं तथा इत्येवं रूपेण यथा निरूपणं क्रियते तद्वत् पूर्णरूपेण हिरण्यस्वरूपरूपेण यत्किमपि भवति चेत् तत्तादृशं रूपम् इति केवलम् उपमया तदीयस्वरूपस्य परिचयः दीयते। अतः तावदेव रूपम् इत्यपि न, तावदेव रूपं न इति चेत् कोऽर्थः, ततोऽतिशायितं तदीयं रूपम् इत्यभिप्रायेणैव तत्सर्वं तत्र श्रुतौ उपदिश्यते। अतः स्पष्टयन्ति हिरण्मयः इति रूपसामान्याच्च सामान्याच्चन्द्रमुखवत्। हिरण्मयः इत्यस्ति खलु, तत्र मयट् प्रत्ययः अस्ति। हिरण्मयः इति चेत् हिरण्यविकारः, यथा दारुमयः इत्यत्र दारुविकारः इत्युच्यते, तादृशविकारार्थे मयट् नास्ति, प्राचुर्यार्थे मयट्। हिरण्यप्रचुरः इत्यर्थः। न मयडत्र विकारमादाय प्रयुज्यते अनारभ्यत्वादात्मनः। आत्मा तु कदापि आरभ्यमानः नास्ति, नित्यः सः। हिरण्मयः इति चेत् हिरण्यविकारः इति चेत् हिरण्यात् उत्पद्यमानः इति खलु भवति, अतः अनित्यः इति स्यात्। अनारभ्यत्वात् परमपुरुषस्य तस्य आरम्भः एव नास्ति, उत्पत्तिरेव नास्ति, अतः हिरण्यविकारः इत्येवं रूपेण उपपादयितुं न शक्यते, अपि तु हिरण्यप्रचुरः इत्यभिप्रायः। प्रचुर हिरण्यस्य दर्शनेन यावान् सन्तोषः भवति, आह्लादः भवति, तावान् आह्लादः हिरण्यपुरुषस्य, तस्य परमपुरुषस्य आप्रनखात् सर्व एव सुवर्णः इत्येवं रूपेण विद्यमानस्य आलोकनेन अस्मत्कृते भवति। यथा दिव्यदेशादिषु विराजमान दिव्यमङ्गलविग्रहविशिष्टवेषेण विद्यमानस्य तस्य हिरण्यकवचादिभूषितस्य तस्य परमपुरुषस्य हिरण्यविग्रहस्य दर्शनेन यावान् सन्तोषः भवति, मोदः भवति, आह्लादः भवति, तावान् आह्लादः तस्य परमपुरुषस्य दर्शनेन भवति। अतः तत्स्वरूपः सः, तत्प्रचुरः सः इत्येवं रूपेण उपपाद्यते इत्यभिप्रायः। इति यथा ज्ञानादिकल्याणगुण आनन्त्यनिर्देशात् अपरिमितकल्याणगुणविशिष्टं परं ब्रह्म इत्यवगम्यते। ज्ञानादिगुणगणवैशिष्ट्यं तत्र उच्यते, अनन्तकल्याणगुणगणवैशिष्ट्यम् उच्यते। तज्ज्ञानादिकमपि निखिलम् अपरिमितं तदीयं रूपादिकं, नाम हिरण्यमपि अपरिमितं हिरण्यम्, अपरिमितं स्वरूपं तस्य एकैकोऽपि गुणः तदीयः अनवधिकातिशयकल्याणगुणगणरूपेण विद्यमानः, गुणरूपेण विद्यमानः। अतः
अपरिमितकल्याणगुणविशिष्टं परं ब्रह्म इत्यवगम्यते। एवम् आदित्यवर्णं पुरुषः इत्यादि निर्देशात् स्वाभिमतस्वानुरूपकल्याणतमरूपः परब्रह्मभूतः पुरुषोत्तमः नारायणः इत्यवगम्यते। आदित्यवर्णः तमसः परस्तात् इत्येवं रूपेण उक्तं तदीयं स्वरूपम्। एवम् उक्तत्वादेव हेतोः तदीयं रूपं परमपुरुषस्य कृते अनुरूपमस्ति। एवं परमपुरुषस्य कृते अभिमतमपि तद्रूपं स्वानुरूपं स्वाभिमतं च तदीयं स्वरूपं तत्कीदृशं तमसः परस्ताद् विद्यमानं तदीयं स्वरूपं। किं तत्स्वरूपम्? आदित्यवर्णस्वरूपं। तदपि आदित्यवर्णं केवलम् उपमारूपेण उच्यमानमेव, यतोहि ततोऽप्यतिशायितं तदीयं रूपं। यतोहि आदित्यस्य कृते अपि प्रकाशप्रदायकः स एव। अतः स्व अभिमत अनुरूपरूपेण विद्यमानं तदीयं। यतोहि सर्वलोकैकनायकः सः परमपुरुषः सर्वकारणरूपेण विद्यमानः तदीयं रूपं तु एतादृशमेव भवेत्। अतः तद्रूपं तत्कृते अनुरूपमपि अस्ति, तद्रूपं तत्कृते अभिमतमपि वर्तते इत्येवं रूपेण ज्ञायते। तत्तादृशः अयं परमपुरुषः पुरुषोत्तमः नारायणः इति ज्ञायते। तथैव सः परमपुरुषः अस्य चिरचिदात्मकस्य प्रपञ्चस्य ईशः, अस्याः महालक्ष्म्याः अपि ईशः। अतः अस्येषाना जगतो विष्णुपत्नी इत्येवं रूपेण उपपादितम्। अतः तादृश कल्याणगुणगणैः विशिष्टः अयं नायिकया अनया महालक्ष्म्या सह विशिष्टः श्रीभूनीलासमेतः इत्यादि रूपेणापि उपपाद्यते। अतः पत्न्यौ इत्येवं रूपेणापि उपपादनं तत्तस्ति। एतादृशगुणगणविशिष्टं श्रीभूनीलादिसमेतं परमपुरुषमेव एते मुक्ताः ये परञ्च तत्रैव नित्यरूपेण वर्तन्ते नित्याः नित्यसूरयः ते सर्वेपि सदा पश्यन्ति। कदाचित् पश्यन्ति इति तु न, सदा पश्यन्ति इत्येवं रूपेण विद्यमानत्वात् नित्यानामपि नित्यत्वात् नित्याः नित्यमेव पश्यन्ति। अतः तदीयं स्वरूपमपि तत्र श्रीभूनीलादिसहितं तदीयं स्वरूपमपि नित्यमेव। अतः अनित्यम् इत्येवं रूपेण कदाचित् एतेषाम् उपासकानां कृते केवलम् अनुग्रहार्थं तदीयं रूपम् इत्येवं रूपेण वा तत् केवलं सगुणावस्थायां विद्यमानं स्वरूपं परमपुरुषस्य इत्येवं रूपेण वा उपपादयितुं न शक्यते। यतोहि मोक्षावस्थायां नित्यसूरिणः अपि नित्यावस्थायां तत् पश्यन्ति, सदा पश्यन्ति सूरयः तमसः परस्तात्। तद्रूपं तमसः परस्ताद् वर्तते। क्षयं तमस्य रजसः पराके रजोरूपम् इदं यद्वर्तते क्षयं तं लोकं तस्मात् परस्ताद् विद्यमानः सः लोकः इति लोकस्यापि उपपादनं वर्तते। लोके नित्यसूरयः सर्वदा पश्यन्ति इत्येवं रूपेणापि वदति। अतः लोकोऽपि नित्यः स्यात्, लोके विद्यमानाः अपि नित्याः, नित्यं नित्यरूपेण विद्यमानाः ते तदीयं स्वरूपं पश्यन्ति। अतः इदं रूपं परमपुरुषस्य सामयिकं रूपं नास्ति, केवलं तात्कालिकं रूपं नास्ति, केवलं पूर्वावस्थायां एतेषां कृते अनुगृह्यमाणं रूपम् उपासकानां कृते इत्येवं रूपेणापि पूर्वपक्षिभिः उक्तरीत्या उपपादयितुं न शक्यते। अतः वाक्यकारवचनादिकं निखिलमपि उपादाय एभिः अत्र भाष्यकारैः प्रदर्शितम् इत्यभिप्रायः। पत्नी परिजनस्थानादीनां च निर्देशात् तथैव ते सन्ति इत्यर्थः। तदेव उक्तं यथाभूतवादिः शास्त्रमिति भाष्यकारैः। यथाह भाष्यकारः
यथाभूतवादिः शास्त्रं शास्त्रं तु यथा वर्तते तथैव उपपादयति सदा पश्यन्ति सूरयः इत्येवं रूपेण शास्त्रम् उपपादयति चेत् शास्त्रे उपपादितं तु तत् यथाभूतमेव यथा वर्तते तथैव उपपादयति शास्त्रम् अतः कदाचिदपि शास्त्रम् अयथार्थवादी न भवितुमर्हति एतदुक्तं भवति यथा सत्यं ज्ञानमनन्तं ब्रह्म इति निर्देशात् परमात्मस्वरूपं समस्त हेय प्रत्यनीक अनवधिकातिशय आनन्दैकतानतया अपरिच्छेद्यतया च सकलेतर विलक्षणं तथा यः सर्वज्ञः सर्ववित् परास्य शक्तिर्विविधैव श्रूयते स्वाभाविकी ज्ञानबलक्रिया च इति तमेव भान्तमनुभाति सर्वं तस्य भासा सर्वमिदं विभाति इत्यादि निर्देशात् निरतिशय असंख्येयाश्च गुणाः सकलेतरविलक्षणाः सत्यं ज्ञानमनन्तं ब्रह्म इत्यत्र स्वरूपरूपं परमपुरुषस्य उपपादितम् अतः तत्सत्यमित्युच्यते तत्सर्वदा विद्यमानमित्युच्यते सत्यस्वरूपम् अनन्तस्वरूपम् इति यदि तत्स्वरूपं तस्य स्वरूपं तर्हि अन्यश्रुतिवाक्येषु यद्यत् प्रतिपादितं तदपि तस्य स्वरूपमेव अतः तद्दर्शयन्ति अस्य परमपुरुषस्य शक्तिः परा विविधा ज्ञानबलक्रियादिकमपि तत् परमपुरुषस्य परं सर्वदा विद्यमानं तस्यैव भान्तमनुभाति सर्वम् अतः तं परमपुरुषं प्रकाशमानमेव अनुसृत्य एते सूर्यचन्द्रनक्षत्रग्रहतारादयः भान्ति अनुभाति सर्वमिदं तस्यैव विभानम् इति असंख्येय अपरिमित कल्याणगुणाः ये श्रुतौ उपपादिताः तेऽपि सर्वेऽपि सुत्युक्ताः अर्थविशेषाः परमपुरुषस्य विलक्षणाः एते सकलेतरविलक्षणाः एते सर्वेऽपि रूपाः परमपुरुषस्य नित्याः एव सर्वदा विद्यमानाः एव नाम स्वरूपरूपवत् एतदपि निखिलं रूपं तदीयं स्वरूपमेव तथा आदित्यवर्णम् इत्यादिनिर्देशात् रूपपरिजनस्थानादयश्च तदीयं रूपं तदीयं स्थानं तदीयपरिजनः सर्वोऽपि सकलेतरविलक्षणाः अन्येषां राजमहाराजादीनां कृते विद्यमानस्वरूपापेक्षयापि विरुद्धलक्षणेन विद्यमानाः सकलेतरविलक्षणाः तत्कृते एव असाधारणरूपेण विद्यमानाः अतः स्व असाधारणाः ते सर्वेपि अनिर्देश्य स्वरूपस्वभावाः इदम् इत्थम् एतावत् इत्येवं रूपेण निर्देष्टुं न शक्यन्ते एवं रूपेण वर्तन्ते तदीय रूपादिकं निखिलमपि तत्तादृश अतिशायितरूपविशिष्टः एव परमपुरुषः तत्तादृश अतिशायितलोकविशिष्टः एव परमपुरुषः स एव सः नारायणः श्रुतौ उपपादितः अतः तदीयं रूपादिकमपि निखिलं लोकादिकमपि निखिलं श्रुत्युक्तरीत्या सर्वदा विद्यमानाः एव केवलं सगुणावस्थायाम् उपासकानां कृते अनुग्रहार्थमेव विद्यमानाः इत्येवं रूपेण उपपादयितुं न शक्यते इत्यभिप्रायः तदग्रे पुनः शब्दगतबोधकत्वशक्तेः स्वाभाविकत्वम् उपपाद्यते श्रुतौ उपपादितम् अर्थतत्त्वं कथं नित्यरूपेण विद्यमानं तदीयं स्वरूपमेव वक्ति इति तु दर्शनीयम् अतः शब्दस्य तत्तादृश स्वाभाविक
गुणवैशिष्ट्यं कीदृशं वर्तते इति अग्रे प्रतिपादयति। तदग्रिमे वर्गे आलोकयामः। वेदाः प्रमाणम् इत्यादिना।